ॐ श्री गणेशाय नमः। अथ श्री महागौरी स्तोत्रम्। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभो गृहो च पादयो। ललाटकर्णो हुं बीजां पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्री जगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा। किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजां पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां। कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शिरसि मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजां पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्री जगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शिरसि मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजां पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्री जगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं धनैश्वरप्रदायिनी। ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वरप्रदायिनी। ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण। संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी। महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शिरसि मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शिरसि मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ। कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ नमो भगवती महागौरी वृषारूढी श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशिखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वां धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं प्रणमाम्यहम्। वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शिरसि मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। श्रीजगदम्बार्पणमस्तु।